नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः